श्रीआदिवाराही सहस्रनामस्तोत्रम्। नमोऽस्तु देवि वाराही जयैङ्कारस्वरूपिणी। जय वाराहि विश्वेशी मुख्यवाराहि ते नमः। वाराहमुखि वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरे नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिनि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवेशि मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वोस्तम्भकरीं वन्दे जिह्वास्तम्भनकारिणीम्। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनम्। शीघ्रं वश्यं च कुरु मे याग्नौ वागात्मिका स्थिता। ठचतुष्टयरूपे त्वां शरणं सर्वदा भजे। हुमात्मिके फड्रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराहि जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। वाराहमुख्यै विद्महे दण्डनाथायै धीमहि तन्नो अर्घि प्रचोदयात्। देव्युवाच। श्रीकण्ठकरुणा सिन्धो दीनबन्धो जगत्पते। भूतिभूषित सर्वाङ्ग परात्परतर प्रभो। कृताञ्जलिपुटा भूत्वा पृच्छाम्येकम् दयानिधे। आद्यायाचित्स्वरूपाय निर्विकारा निरञ्जना। बोधातीता ज्ञानगम्या कूटस्थानन्दविग्रहा। अग्राह्यातीन्द्रिया शुद्धा निरीहा स्वावभासिका। गुणातीता निष्प्रपञ्चा ह्यवाङ्मनसगोचरा। प्रकृतिर्जगदुत्पत्तिस्थितिसंहारकारिणी। रक्षार्थे जगतां देवकार्यार्थं वा सुरद्विषाम्। नाशाय धत्ते सा देहम् तत्तत्कार्यैकसाधनम्। तत्र भूधरणार्थाय यज्ञविस्तारहेतवे। विद्युत्केशहिरण्याक्ष बलाकादिवधाय च। आविर्बभूव या शक्तिर्घोरा भूदाररूपिणी। वाराही विकटाकारा दानवासुरनाशिनी। सद्यः सिद्धिकरी देवी घोरा घोरतरा शिवा। तस्याः सहस्रनामाख्यम् स्तोत्रम् मे समुदीरय। कृपालेशोऽस्ति मयि चेत् भाग्यं मे यदि वा भवेत्। अनुग्राह्या यद्यहं स्याम् तदा वद दयानिधे। ईश्वर उवाच। साधु साधु वरारोहे धन्या बहुमतासि मे। शुश्रूषादिसमुत्पन्ना भक्तिश्रद्धा समन्विता। सहस्रनाम वाराह्या सर्वसिद्धिविधायि च। तव चेन्न प्रवक्ष्यामि प्रिये कस्य वदाम्यहम्। किन्तु गोप्यम् प्रयत्नेन संरक्ष्यम् प्राणतोऽपि च। विशेषतः कलियुगे न देयम् यस्य कस्यचित्। सर्वेऽन्यथा सिद्धिभाजो भविष्यन्ति वरानने। ॐ अस्य श्रीवाराही सहस्रनामस्तोत्रस्य महादेव ऋषिः, वाराही देवता, ऐं बीजम्, क्रों शक्तिः, हुं कीलकम्। मम सर्वार्थसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। ॐ वाराही वामनी वामा बगला वासवी वसुः वैदेही वीरसूर्बाला वरदा विष्णुवल्लभा वन्दिता वसुदा वश्या व्यात्तास्या वञ्चिनी बला वसुन्धरा वीतिहोत्रा वीतरागा विहायसी सर्वाखनिप्रिया काम्या कमला काञ्चनी रमा धूम्रा कपालिनी वामा कुरुकुल्ला कलावती याम्याग्नेयी धरा धन्या धर्मिणी ध्यानिनी ध्रुवा धृतिर्लक्ष्मीर्जया तुष्टिः शक्तिर्मेधा तपस्विनी वेधा जया कृतिः कान्तिः स्वाहा शान्तिर्दमारतिः लज्जामति स्मृतिर्निद्रा तन्द्रा गौरी शिवा स्वधा चण्डी दुर्गा भया भीमा भाषा भामा भयानका भूधरा भयापहा भीरुर्भैरवी भङ्गरा भटी घुर्घुरा घोषणा घोरा घोषिणी घोणसंयुता घना घना घर्घरा च घोणयुक्ता घनाशिनी पूर्वाग्नेयी पातु याम्या वायव्युत्तरवारुणी ऐशान्यूर्ध्वाधस्थिता च पृष्ठा दक्षाग्रवामगा हृन्नाभिब्रह्मरन्ध्रार्घस्वर्गपातालभूमिगा ऐं श्री ह्रीः क्लीं तीर्थगतिः प्रीतिर्धीर्गीः कलाव्यया ऋग्यजुस्सामरूपा च परायात्रिन्युदुम्बरा गदासि शक्तिचापेषु शूलचक्रक्रष्टिधारिणी जरती युवती बाला चतुरङ्गबलोत्कटा सत्याक्षरा चाधिभेत्री धात्री पात्री परापटुः क्षेत्रज्ञा कम्पिनी ज्येष्ठा दूरधर्षा दुरन्धरा मालिनी मानिनी माता माननीया मनस्विनी महोत्कटा मन्युकरी मनुरूपा मनोजवा मेदस्विनी मद्यरता मधुपा मङ्गलामरा माया माता मयहरी मृडानी महिला मृतिः महादेवी मोहहरी मञ्जुर्मृत्युञ्जयामला मांसला मानवा मूला। महारात्रिर्महालसा। मृगाङ्का मीनकारी स्यान् महिषघ्नी मदन्तिका। मूर्च्छा मोहमृषा मोघा मदमृत्युमलापहा। सिंहर्क्षमहिषव्याघ्रमृगक्रोडाननाधुनी। धरिणी धारिणी धेनुर्धरिद्री धावनी धवा। धर्मध्वना ध्यानपरा धनधान्यधरा प्रदा। पापदोषरिपुव्याधि नाशिनी सिद्धिदायिनी। कलाकाष्ठात्र पापक्षाहस्त्रुटिश्वासरूपिणी। समृद्धा सुभुजा रौद्री राधाराकारमारणिः। रामारतिः प्रिया रुष्टा रक्षिणी रविमध्यगा। रजनी रमणी रेवा रङ्किनी रञ्जिनी रमा। रोषा रोषवती रूक्षा करिराज्यप्रदारता। रूक्षा रूपवती रास्या रुद्राणी रणपण्डिता। गङ्गा च यमुना चैव सरस्वती स्वसूर्मधुः। गण्डकी तुङ्गभद्रा च कावेरी कौशिकी पटुः। खड्वो रगवती चारा सहस्राक्षा प्रदर्दना। सर्वज्ञा शाङ्करी शास्त्री जटाधारिण्ययोरदा। यावनी सौरभी कुब्जा वक्रतुण्डा वधोद्यता। चन्द्रापीडा वेदवेद्या शङ्खिनी नीललोहिता। ध्यानातीता परिच्छेद्या मृत्युरूपा त्रिवर्गदा। अरूपा बहुरूपा च नानारूपा नतानना। वृषा कपिर्वृषारूढा वृषेशी वृषवाहना। वृषप्रिया वृषावर्ता वृषपर्वा वृषाकृतिः। कोदण्डिनी नागचूडा चक्षुष्या परमार्थिका। दुर्वासा दुर्ग्रहा देवी सुरावासा दुरारिहा। दुर्गा राधा दुर्गहन्त्री दुराराध्या दवीयसी। दुरावासा दुःप्रहस्ता दुःप्रकम्पा दुरूहिणी। सुवेणी श्रमणी श्यामा मृगव्याधार्कतापिनी। दुर्गा तार्क्षी पाशुपती कौणपी कुणपाशना। कपर्दिनी कामकामा कमनीया कलोज्ज्वला। कासावहृत्कारकाणी कम्बुकण्ठी कृतागमा। कर्कशा कारणा कान्ता कल्पा कल्पा कटङ्कटा। श्मशाननिलया भिन्नी गजारूढा गजापहा। तत्प्रिया तत्पराराया स्वर्भानुः कालवञ्चिनी। शाखा विशाखा गोशाखा सुशाखा शेषशाखिनी। व्यङ्गा शुभाङ्गा वामाङ्गा नीलाङ्गानङ्गरूपिणी। साङ्गोपाङ्गा च शारङ्गा शुभाङ्गा रङ्गरूपिणी। भद्रा सुभद्रा भद्राक्षी सिंहिका विनतादितिः। हृद्या वद्या सुपद्या च गद्यपद्यप्रिया प्रसूः। चर्चिका भोगवत्यम्बा सारसी शबरी नटी। योगिनी पुष्कलानन्ता। परा साङ्ख्या शची सती। निम्नगा निम्ननाभिश्च सहिष्णुर्जाकृती लिपिः। दमयन्ती दबीदण्डोद्दण्डिनी दारदायिका। दीपिनी धाविनी धात्री दक्षकन्या दरिद्रती। दाहिनी द्रविणी दर्वी दण्डिनी दण्डनायिका। दानप्रिया दोषहन्त्री दुःखदारिद्र्यनाशिनी। दोषदा दोषकृद्दोग्ध्री दोहदा देविकादना। दर्वीकरी दुर्वलिता दुर्युगाद्वयवादिनी। चराचरानन्तवृष्टिरुन्मत्ता कमलालसा। तारिणी तारकान्तारा परमात्मा कुब्जलोचना। इन्दुर्हिरण्यकवचा व्यवस्था व्यवसायिका। ईशनन्दा नदीनागी यक्षिणी सर्पिणी वरी। सुधासुरा विश्वसहा सुवर्णाङ्गदधारिणी। जननी प्रीतिपाकेरुः साम्राज्ञी संविदुत्तमा। अमेयारिष्टदमनी पिङ्गलालिङ्गधारिणी। चामुण्डा प्लाविनी हाला मृगज्योतिरुरुक्रमा। सुप्रीतिका च सुग्रीवा हव्यवाहा प्रलापिनी। नभस्या माधवी ज्येष्ठा शिशिराज्वालिनी रुचिः। शुक्ला शुक्रा शुचा शोका शुकी भेकी पिकी भगी। पृषदश्वानभो योनि सुप्रतीका विभावरी। गर्विता गुर्विनी गण्या गुरुर्गुरुतरी गया। गन्धर्वी गणिका गुन्द्रा गारुडी गोपिकाग्रगा। गणेशी गामिनी गन्त्री गोपतिर्गन्धिनी गवी। गर्जिता गाननी गोना गोरक्षा गोवितां गतिः। ग्राचिकी ग्राचिहृद्गोष्ठी गर्भरूपा गुणैषिणी। पारस्करी पाञ्चनदा बहुरूपा विरूपिका। ऊहा व्यूहा दुरूहा च सम्मोहा मोहहारिणी। यज्ञविग्रहिणी यज्ञा यायजूका यशस्विनी। अग्निष्टोमोऽत्यग्निष्टोमो वाजपेयश्च षोडशी। पुण्डरीकोऽश्वमेधश्च राजसूयश्च नाभसः। स्विष्टकृद्बहु सौवर्णो गोसवश्च महाव्रतः। विश्वजिद्ब्रह्मयज्ञश्च प्राजापत्यः शिलायवः। अश्वक्रान्तो रथक्रान्तो विष्णुक्रान्तो विभावसुः। सूर्यक्रान्तो गजक्रान्तो बलिभिन्नागयज्ञकः। सावित्री चार्धसावित्री सर्वतो भद्रवारुणः। आदित्यामयगोदोह गवामयमृगामयाः। सर्पमयः कालपिञ्चः कौण्डिन्योपनकाहलः। अग्निविद्वादशागः। स्वोपांशुः सोमदोहनः। अश्वप्रतिग्रहो बर्हिरथोऽभ्युतयर्धिराट्। सर्वस्वदक्षिणो दीक्षा सोमाख्या समिदाह्वयः। कठायनश्च गोदोगः स्वाकाकारस्तनूनपात्। दण्डापुरुषमेधश्च श्येनो वज्र इषुर्यमः। अङ्गिराकङ्गभेरुण्डा चान्द्रायणपरायणा। ज्योतिष्टोमः कुतो दर्शो नन्दाख्यः पौर्णमासिकः। गजप्रतिग्रहो रात्रिः सौरभः शाङ्कलायनः। सौभाग्यकृच्च कारीशो वैतलायनरामटी। शोचिष्कारी नाचिकेतः शान्तिकृत्पुष्टिकृत्तथा। वैनतेयोच्चाटनौ च वशीकरणमारणे। त्रैलोक्यमोहनो वीरः कन्दर्पबलशातनः। शङ्खचूडो गजच्छायो रौद्राख्यो विष्णुविक्रमः। भैरवः कवहाख्यश्चावभृथोष्टा कपालकः। श्रौषट्वौषट्वषट्कारः पाकसंस्थापरिश्रुती। चयनो नरमेधश्च कारीरीरत्नदानिका। सौत्रामणी च भारुन्दा बार्हस्पत्यो बलङ्गमः। प्रचेता सर्वसत्रश्च गजमेधः करम्भकः। हविः संस्था सोमसंस्था पाकसंस्था गरुद्मती। सत्यसूर्यश्चमसः सृक्स्रुवोलूखलमेक्षणी। चपलो मन्थिनी मेढी यूपः प्राग्वंशकुञ्जिका। रश्मिरशुश्च दोभ्यश्च वारुणोदः पविः कुथा। आप्तोर्यामो द्रोणकलशो मैत्रावरुण आश्विनः। पात्नीवतश्च मान्थी च हार्यो जन एव च। प्रतिप्रस्थानशुक्रौ च सामिधेनी समित्समा। होताध्वर्युस्तथोद्गाता नेता त्वष्टा च योत्रिका। आघ्नीद्रोच्छवगाष्टावग्रावस्तुत्प्रतर्दकः। सुब्रह्मण्यो ब्राह्मणश्च मैत्रावरुणवारुणौ। प्रस्तोता प्रतिप्रस्थाता यजमाना ध्रुवन्त्रिका। आमीक्षामीषदाज्यं च हव्यं कव्यं च रुःपयः। जुहूद्भृणो भृद्ब्रह्मा त्रयी त्रेतातरश्विनी। पुरोडाशः पशुकर्षः प्रेक्षणी ब्रह्मयज्ञिनी। अग्निजिह्वादद्भरो मा ब्रह्मशीर्षा महोदरी। अमृतप्राशिका नारायणी नग्नादिगम्बरा। ओङ्कारिणी चतुर्वेदरूपा श्रुतिरनुल्बणा। अष्टादशभुजारम्भा सत्या गगनचारिणी। भीमवक्त्रा महावक्त्रा कीर्तिरा कृष्णपिङ्गला। कृष्णमूर्धा महामूर्धा घोरमूर्धा भयानना। घोरानना घोरजिह्वा घोररावा महाव्रता। दीप्तास्या दीप्तनेत्रा चण्डप्रहरण जटी। सुरभी सौनभी वीची छाया सन्ध्या च मांसला। कृष्णा कृष्णाम्बरा कृष्ण शार्ङ्गिनी कृष्णवल्लभा। त्रासिनी मोहिनी द्वेष्या मृत्युरूपा भयावहा। भीषणा दानवेन्द्रघ्नी कल्पकर्त्री क्षयङ्करी। अभया पृथिवी साध्वी केशिनी व्याधिजन्महा। अक्षोभ्याह्लादिनी कन्या पवित्रारोपिणी शुभा। कन्या देवी सुरादेवी भीमा देवी मदन्तिका। शाकम्बरी महाश्वेता धूम्रा धूम्रेश्वरीश्वरी। वीरभद्रा महाभद्रा महादेवी महासुरी। श्मशानवासिनी दीप्ता चितिसंस्था चितिप्रिया। कपालहस्ता खट्वाङ्गी खड्गिनी शूलिनी हली। कान्तारिणी महायोगी योगमार्गायुगग्रहा। धूम्रकेतुर्महास्यायुर्युगानाम् परिवर्तिनी। अङ्गारिण्यङ्कुशकरा घण्टावर्णा च चक्रिणी। वेताली ब्रह्मवेताली महावेतालिका तथा। विद्याराज्ञी मोहराज्ञी महाराज्ञी महोदरी। भूतं भव्यं भविष्यं च साङ्ख्यं योगस्ततो दमः। अध्यात्मं चाधिदैवं च आदिभूतांश एव च। घण्टारवा विरूपाक्षी शिखिच्छित्स्री च यप्रिया। खड्गशूलगदाहस्ता महिषासुरमर्दिनी। मातङ्गी मत्तमातङ्गी कौशिकी ब्रह्मवादिनी। उग्रतेजा सिद्धसेना जृम्भिनी मोहिनी तथा। जया च विजया चैव विनता कद्रुरेव च। धात्री विधात्री विक्रान्ता ध्वस्ता मूर्छा च मूर्छनी। दमनी दामिनी दम्या छेदिनी तापिनी तपी। बन्धिनी बाधिनी बन्ध्या बोधातीता बुधप्रिया। हरिणी हारिणी हन्त्री धरिणी धारिणी धरा। विसाधिनी साधिनी च सन्ध्या साङ्गोपनी प्रिया। रेवती कालकर्णी च सिद्धिलक्ष्मीररुन्धती। धर्मप्रिया धर्मरतिः धर्मिष्ठा धर्मचारिणी। व्युष्टिः ख्यातिः सिदीवाली कुहू ऋतुमती मृतिः। त्वाष्ट्री वैरोचनी मैत्री नीरजा कैटभेश्वरी। भ्रमणी भ्रामणी भ्रामा भ्रमरी भ्रामरी भ्रमा। निष्कला कलहा नीता। कौलाकारा कलेबरा। विद्युज्जिह्वा वर्षणी च हिरण्याक्षनिपातिनी। जितकामा कामृगया कोला कल्पाङ्गिनी कला। प्रधाना तारका तारा हितात्मा हितभेदिनी। दुरक्षरा परं ब्रह्म महाताना महाहवा। वारुणी व्यरुणी वाणी वीणा वेणी विहङ्गमा। मोदप्रिया मोदकिनी प्लवनी प्लाविनी प्लुतिः। अजरा लोहिता लाक्षा प्रतप्ता विश्वभोजिनी। मनोबुद्धिरहङ्कारः क्षेत्रज्ञा क्षेत्रपालिका। चतुर्वेदा चतुर्भारा चतुरन्ता चरुप्रिया। चर्विणी चोरिणी चारी चाङ्करी चर्मभैरवी। निर्लेपा निष्प्रपञ्चा च प्रशान्ता नित्यविग्रहा। स्तव्या स्तवप्रिया व्याला गुरुराश्रितवत्सला। निष्कलङ्का निरालम्बा निर्द्वन्द्वा निष्परिग्रहा। निर्गुणा निर्मला नित्या निरीहा निरघानवा। निरिन्द्रिया निराभासा निर्मोहा नीतिनायिका। निरिन्धना निष्कला च लीलाकारा निरामया। मुण्डा विरूपा विकृता पिङ्गलाक्षी गुणोत्तरा। पद्मगर्भा महागर्भा विश्वगर्भा विलक्षणा। परमात्मा परेशानी परापारा परन्तपा। संसारसेतुः क्रूराक्षी मूर्च्छा मत्ता मनुप्रिया। विस्मया दुर्जया दक्षा तनुहन्त्री दयालया। परब्रह्मानन्दरूपा सर्वसिद्धिविधायिनी। एवमुड्डामरतन्त्रान् मयोद्धृत्य प्रकाशितम्। गोपनीयम् प्रयत्नेन नाख्येयम् यस्य कस्यचित्। यदीच्छसि द्रुतम् सिद्धिम् ऐश्वर्यम् चिरजीविताम् आरोग्यम् नृपसम्मानम् तदा नामानि कीर्तयेत्। नाम्नाम् सहस्रम् वाराह्याः मया ते समुदीरितम्। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। अश्वमेधसहस्रस्य वाजपेयशतस्य च पुण्डरीकायुतस्यापि फलम् पाठात् प्रजायते। पठतः सर्वभावेन सर्वास्युः सिद्धयः करे। जायते महदैश्वर्यम् सर्वेषाम् दयितो भवेत्। धनसारायते वह्निः अगाधोऽब्धिः कनायते। सिद्धयश्च तृणायन्ते विषमप्यमृतायते। हारायन्ते महासर्पाः सिंहः क्रीडामृगायते। दासायन्ते महीपालाः। जगन्मित्रायतेऽखिलम्। तस्मान्नाम्नां सहस्रेण स्तुता सा जगदम्बिका। प्रयच्छत्यखिलान् कामान् देहान्ते परमां गतिम्। इति उड्डामरतन्त्रान्तर्गतम् श्रीआदिवाराही सहस्रनामस्तोत्रम् सम्पूर्णम्। శ్రీ మోక్షిత భక్తివాహిని. మాకు తొందరగా అమ్మవారి అనుగ్రహం కావాలి, దానికి ఏదైనా మార్గం ఉన్నదా అంటే హయగ్రీవుడు చెప్పాడు ఆ మార్గాన్ని అగస్త్య మహర్షికి. ఏమిటి ఆ మార్గం అంటే, అమ్మవారికి సంబంధించి కొన్ని నామాలున్నాయి, ఆ నామాలు చేస్తే చాలు అమ్మవారు అనుగ్రహిస్తుంది అన్నారు. నామాలంటే ఎన్ని నామాలు? అష్టోత్తర శతనామాల అంటే 108 నామాల, లేదంటే సహస్రం 1000 నామాల? అమ్మో, 108 చదవాలన్నా 1000 చదవాలన్నా చాలా సమయం పడుతుంది, అసలు అవి మేము చదవగలుగుతామా అని అనుకోవచ్చు. కాదు కాదు, వారాహిదేవి కోసం ఆమె అనుగ్రహం కోసం అంత కష్టపడాల్సిన పనేమీ లేదు. 12 నామాలు, ద్వాదశ నామావళి ఉన్నది అమ్మవారికి సంబంధించి. అవి చదివితే చాలు అమ్మవారి అనుగ్రహం వస్తుంది. చదవాలా? చదవని కూడా చదవక్కర్లేదు, వింటే చాలు. మన మనస్సుతో, చెవులతో వినాలనుకోకండి. చెవులతో ఈ చెవిలో విని ఆ చెవిలో వదిలేయటం కాదు. చెవుల ద్వారా మన మనస్సుతో విని ఆ 12 నామాలను మన మనస్సుకి ఎక్కించుకుంటే చాలు, వారాహిదేవి అనుగ్రహం చాలా త్వరగా వస్తుందిట. ఏమిటి ఆ 12 నామాలు అంటే, హయగ్రీవ మహర్షి అగస్త్యుడితో చెప్తున్నాడు, శృణు ద్వాదశ నామాని తస్యా దేవ్యాః ఘటోద్భవ ఏషా మాకర్ణ నామాత్రాత్ ప్రసన్నా సా భవిష్యతి. ఓ ఘటోద్భవ, ఓ కుంభ సంభవ అగస్త్య మహర్షి, ఈ 12 నామాలు ఉన్నాయ్యా వరాహీదేవికి సంబంధించింది. ఈ 12 నామాలు వింటే చాలు, ఎవరైనా సరే అమ్మవారికి సంబంధించినటువంటి 12 నామాలు గనక ఆలకిస్తే శ్రద్ధతో ఆ వారాహీదేవి అనుగ్రహం కలుగుతుంది, అమ్మవారు ప్రసన్నమవుతుంది అని చెప్పారు. 12 నామాలు అంటున్నారు, అవి ఏమన్నా చాలా కష్టంగా ఉంటాయా అంటే మీరే వినండి, ఆ నామాలు ఎంత అద్భుతంగా ఉంటాయో, ఎంత సులువుగా ఉంటాయో, అమ్మవారు ఎంత భక్త సులభురాలో ఈ నామాలు వింటే తెలుస్తుంది మనకి. అంటే ఈ నామాల ద్వారా అమ్మవారిని పిలిస్తే పలుకుతుందిట. ఏమిటి ఆ 12 నామాలు అంటే, పంచమ్యై నమః, ఓం దండనాథాయై నమః, ఓం సంగీతాయై నమః, ఓం సమయేశ్వర్యై నమః, ఓం సమయ సంగీతాయై నమః, ఓం వారాహ్యై నమః, ఓం బోధ్రిణ్యై నమః, ఓం శివాయై నమః, ఓం వార్తాళ్యై నమః, ఓం మహాసేనాయై నమః, ఓం ఆజ్ఞాచక్రేశ్వర్యై నమః, ఓం హరిగ్నే నమః.